नमः कमलनाभाय नमस्ते जलशायिने नमस्ते केशवानंद वासुदेवा नमोस्तुते वासनाद वासुदेवस्य वासितं भुवनात्रयं सर्वभूतानि वासोऽसि वासुदेवा नमोस्तुते शंकरं शंकराचार्यं केशवं बादरायणं अवे ततो विराड जायत विराजो अधिपुरुषः सजातो अत्यर्ष्य तपस्तात् भूमिमधो पुरः तस्माद्यज्ञात् सर्वहुदः संभृतं पृखदाजं पशुंस्तां क्षते वायव्यानारण्याग्राम्यास्तदे तस्माद्यज्ञात् सर्वहुदरिजः छंदागुंशजगिरे तस्माद्यजस्तस्मादजायत तस्मादश्वा अजायन्त जे केचो भयादतः गावोह जगिरे तस्माद्जाता अजावयः तञ्जज्ञं वरेः किप्रोक्षन् पुरुकं जातमग्रदः तेन देवा अयजन्त शाध्यारिकयश्च जे यत्पुरुकं व्यदधुः कतिधा व्यकल्पयन् मुखं किमस्याशिति किं बाहो किमोरोपादा उच्चैते ब्राह्मणोऽस्य मुखमाशित बाहोराजन्यः कृतः ओरो तदस्य तद्वैश्यः प्रतिभाङ्गुं श्रोत्रो अजायत चन्द्रमा मनसो जातश्चक्षोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणसमुखा अग्निरजायत नाभ्या आशीदन्तरिक्षगुं शेष्ण द्यौषमवृदत पृथिव्यां भूमिर्दृशः श्रोत्रः तदा लोकान् अकल्पयन् यत्पुरुखेण हविखा देवः जग्रमतन्वद वसन्तोषाशीदाजं ग्रीक्मयत्मः शरद्धवेः सताशासन् परिधयस्त्रीः शतसमिधः कृताः देवा जगन्तन्वाना अवत्नन् पुरुखं पशुं यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमा।